प्रार्थनां कुर्मः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। इदानीं पूर्वतनकक्षासु पुटसङ्ख्या 149 149 पुटसङ्ख्या अथवा 49,100 पुटे एकः श्लोकः अवशिष्टः आसीत्। नमस्तुङ्गशिरश्चुम्बितचन्द्रचामरचारवे त्रैलोक्यनगरारम्भमूलस्तम्भाय शम्भवे इति। तस्य भावं वयम् अधः पठितवन्तः। तं भावम् एकवारम् अवलोकयामः चेत् उपरि समासस्य सरलता भवति। प्रथमं भावं पश्यतु। उन्नते शिरसि, तत्र विशेषणविशेष्यभावसमासः अस्ति। उन्नतं शिरः उन्नतशिरः, विशेषणविशेष्यभावः कर्मधारयः। उन्नतशिरसि यः स्थितः सः उन्नतशिरे स्थितः अस्ति इति। अत्र उन्नतम् इति शब्दस्य पर्यायपदमस्ति श्लोके। अस्तु, प्रथमं भावार्थं पश्यन्तु। तादृशचन्द्ररूपमेव चामरं। చామరం భిన్నతయా నసి చామరం అంటే తెల్లటి వెంట్రుకలతోటి మనకి ఇంతకు ముందర ఈ మధ్య లేదు కానివ్వండి, మా చిన్నప్పుడు భగవతః వీజనం భవతి స్మ. విసినికర్ర స్థానంలో ఇలా తెల్ల వెంట్రుకలు ఉన్నటువంటి ఒక బ్రష్ లాంటి దాంతో వీచి గాలి వీయడానికి విసినికర్ర స్థానంలో దాన్ని వాడతారు. దాన్ని చామరము అంటారు. శివస్య చామరం భిన్నం నాస్తి. चामरस्य गुणः अस्ति श्वेतवर्णः। तादृशश्वेतवर्णयुक्तः चन्द्रः एव चामरः। चन्द्ररूपेण चामरः, चन्द्रः एव चामरः, चन्द्रचामरः। कः भवति समासः अत्र? कर्मधारये अवधारणापूर्वपदः कर्मधारये समासः। तादृशचामरेण चारु शोभमानः यः अस्ति सः शिवः। तस्मै नमः इति भावार्थः। द्वितीयमपि पदं पठामः, अनन्तरं समासविग्रहवाक्यम् एकैकं पश्यामः। यश्च यः, तादृशः कः अस्ति सः? त्रैलोक्यरूपस्य नगरस्य आरम्भे मूलस्तम्भः इव आचरति। మూలస్తంభం అంటే పునాదిరాయి అనుకోవచ్చు, లేదు మేరుదండము అనొచ్చు, బ్యాక్ బోన్ అంటాం ఇంగ్లీష్. దాన్ని మూలస్తంభము అంటాం. అంటే ఏదైనా నగరము నిర్మించేటప్పుడు గ్రామాల్లో బొడ్డురాయి అంటారు. అలాగే మూలస్తంభము నగరస్య నిర్మాణस्य गृहस्य पुनादि एवं नगरस्य मूलस्तम्भः भवति, नाम प्रधानः भवति कश्चन। कीदृशस्य? सम्पूर्णनगरस्य, कस्य? सम्पूर्णनगरस्य। तत् नगरं किं? भाग्यनगरं, विजयवाडा, तिरुपति, विशाखपट्टनं न। एतत् सम्पूर्णं त्रैलोक्यम् यदि एकं नगरं चिन्तयामः, तादृशसम्पूर्णनगरस्य एकस्य मूलस्तम्भः अस्ति अयं शिवः। तस्मै शम्भवे नमः। तत्र उपरि समासविग्रहं पश्यामः। तुङ्गं शिरः तुङ्गशिरः। तुङ्गम् इत्युक्ते कः अर्थः? उन्नतम्। उन्नतं। तुङ्गं भवनं। तत्र संस्कृतभारत्याः एकं गीतमपि अस्ति। राघव माधव सीते ललिते के विमानयानं रचयामा इति गीतं। तत्र तुङ्गं भवनं, तुङ्गं शिखरम् इति लोकेपि उदाहरणानि सन्ति। शिखरं कीदृशं भवति? तुङ्गं भवति, उन्नतं भवति। तथा शिवस्य शिरः अपि तुङ्गं शिरः। कः समासः? विशेषणपूर्वपदः समासः। विशेषणपूर्वपदकर्मधारय। तुङ्गं शिरः चुम्बति इति
తుంగశిరశ్చుంబి తాకేటువంటి వాడు एतदस्ति उपपदसमासः कः समासः अस्ति एषः उपपदसमासः ह्यः वयं पठितवन्तः कुम्भकारः लोहकारः इव उपपदसमासः अत्र भवति कथं विग्रहः इत्युक्ते तुङ्गं शिरः तुङ्गश्चिरः शिरः तुङ्गशिरः चुम्बति इति तुङ्गशिरश्चुम्बि इति समासः एषः अस्ति उपपदसमासः దానిని ముట్టుకున్నవాడు అంటుకున్నవాడు లేదు ముద్దాడేవాడు ఇట్లా రకరకాల అర్థం చుంబనం అంటే కలవడము అంటుకోవడము ఇత్యర్థः एकः पुनः एतत् चुम्बी कः अस्ति चन्द्रः तर्हि एतत् तस्य विशेषणमस्ति चन्द्रस्य विशेषणमस्ति चन्द्रः कीदृशः अस्ति तुङ्गशिरश्चुम्बी चन्द्रः विशेषणपूर्वपदकर्मधारया समासः तुङ्गशिरश्चुम्बी चन्द्रः उन्नतः शिखरः तुङ्गं शिरः उन्नतः शिखरः श्वेतं पुष्पम् इव तुङ्गशिरश्चुम्बी चन्द्रः अत्र चुम्बिन् इति नकारान्तशब्दः दानिनि अंटुकुन्नवाडु चुम्बति इति चुम्बी विग्रहवाक्यं तुङ्गशिरश्चुम्बी चन्द्रः तुङ्गशिरश्चुम्बि चन्द्रः अत्र कर्मधारय समासः तुङ्गशिरश्चुम्बि चन्द्रः एव चामरः तुङ्गशिरश्चुम्बि चन्द्रचामरः अत्र कः समासः अस्ति अवधारण पूर्वपदकर्मधारय समीचीनं तुङ्गशिरश्चुम्बि चन्द्र चामरः चामरेण चारु शोभते तेन अयं चारु सुंदरः चारु शब्दस्य अर्थः सुंदरः इत्यर्थः तुङ्गशिरश्चुम्बि चन्द्रचामरेण चारु सुंदरः यः सः तुङ्गशिरश्चुम्बि चन्द्रचामरचारः चारुः चारुः इत्यर्थः तेन चारु इति तृतीया तत्पुरुष समासः अत्र अस्ति तुङ्गशिरश्चुम्बि चन्द्रचामरेण चारु तुङ्गशिरश्चुम्बि चन्द्रचामर चारुः इति तृतीया तत्पुरुष समासः तेन सुन्दरः जातः अस्ति इति तृतीया तत्पुरुष समासः अत्र समस्या समाधानं प्राप्तवन्तः प्रथमपादे आं महोदय सम्यक् आवश्यकं चेत् लिखितवन्तः स्युः अथवा रेकार्डिङ्ग् जायमानमस्ति पुनः भवन्तः लेखितुं शक्नुवन्ति आम् द्वितीयपादस्य पश्यामः त्रैलोक्यम् एव नगरं त्रैलोक्यनगरं कः समासः अवधारण त्रैलोक्यमेव नगरमस्ति नगरं किम् एकं नगरं न एतत् सम्पूर्णत्रैलोक्यं मिलित्वा यदि एकं नगरम् इति चिन्तयामः त्रैलोक्यनगरम् अवधारणपूर्वपदं त्रैलोक्यनगरस्य आरम्भः त्रैलोक्यनगरारम्भः कः समासः षष्ठी तत्पुरुषः त्रैलोक्यनगरारम्भस्य मूलस्तम्भः त्रैलोक्यनगरारम्भमूलस्तम्भः कः समासः आरम्भे मूलस्तम्भः क्षम्यतां अत्र विग्रह भावं पश्यन्तु त्रैलोक्यनगरारम्भे मूलस्तम्भः त्रैलोक्यनगरमूलस्तम्भः इव क्षम्यतां मूलस्तम्भः इव इति स्वीकरणीयं क्षम्यतां त्रैलोक्यनगरारम्भे मूलस्तम्भः इव त्रैलोक्यनगरारम्भमूलस्तम्भः अत्र कः समासः अस्ति उपमान उत्तरपदकर्मधारय मूलस्तम्भः इव ఉపమానం మూలస్తంభము అది ఉత్తర పదంలో ఉంది కాబట్టి ఉపమాన ఉత్తర పద కర్మధారయం అదే ఉపమానం ముందర ఉన్నట్లయితే ఉపమాన పూర్వపద కర్మధారయం వస్తుంది ఆ రెండిట్లో అదే భేదం ఉపమానం ఏమిటి ఇక్కడ
उपमानं मूलस्तम्भः मूलस्तम्भः इव कस्य तु तुलना क्रियते शिवस्य शिवः एव मूलस्तम्भः इव तिष्ठति इत्यर्थः अतः सा मूलस्तम्भः वस्तुतः नास्ति किन्तु मूलस्तम्भः इव अस्मान् रक्षति अस्मान् पोषयति इति भावः अतः त्रैलोक्यनगरारम्भे मूलस्तम्भः इव त्रैलोक्यनगरारम्भमूलस्तम्भः तस्मै त्रैलोक्यनगरारम्भमूलस्तम्भाय शिवाय शम्भवे महेश्वराय इति रामायणे नाम तादृशशिवाय नमः शम्भवे नमः शिवाय नमः कीदृशशिवाय तुङ्गशिरश्चुम्बिचन्द्रचामरचारवे त्रैलोक्यनगरारम्भमूलस्तंभाय च నమః అంటే శంభవే అనే దానికి పైన ఉన్నటువంటిది ఒకటి కింద ఉండేటువంటి రెండు విశేషణాలు మర్యాద పురుషోత్తమాయ శ్రీరామాయ నమః ఇది వాక్యం చింతయంతి అత్ర నమః కస్మై రామాయ కీదృశాయ రామాయ మర్యాద పురుషోత్తమాయ దశరథనందనాయ లక్ష్మణాగ్రజాయ सीतापतये एतानि सर्वाणि रामस्य विशेषणानि भवन्ति तथा एतत् पदद्वयमपि शिवस्य विशेषणम् अस्तु अत्र कोऽपि संशयः प्रष्टुं शक्नोति महोदय सामान्यतः उपमानोत्तरकर्मधारय समासे एवं दृश्यते पुरुषव्याघ्रः पुरुषः व्याघ्रः इव नरशार्दूलः नरः शार्दूलः इव तत्र उभयोरपि प्रथमा विभक्तिरेव भवति अत्र आरम्भे मूलस्तम्भः आरम्भः मूलस्तम्भः इव तर्हि वयम् उपमानोत्तरपदकर्मधारः इति स्वीकर्तुं शक्नुमः किन्तु आरम्भे मूलस्तम्भः कथम् उपमानोत्तरं भवति इति सन्देहः एकवारं वदामि नरः शार्दूलः इव नरशार्दूलः అది విగ్రహవాక్యం చెప్పారు కదా సప్తమే सत्यं तथैव अत्रापि विग्रहवाक्यं महोदयस्य प्रश्नः अस्ति प्रश्नः उचितः अस्ति नरः एव शार्दूलः इव इति विग्रहवाक्यं नरः एव अस्ति सः शार्दूलः एव अस्ति नरशार्दूलः इति किन्तु अत्र त्रैलोक्यनगरारम्भे मूलस्तम्भः इव इति कथने आरम्भे इति सप्तमी विभक्तिः अस्ति अत्र प्रथमा अस्ति तर्हि मूलस्तम्भस्य एतस्य सम्बन्धः नास्ति खलु इति प्रश्नः अत्र यथा समानाधिकरणं व्यधिकरणं बहुव्रीहिं वयं पठितवन्तः खलु महोदय समानाधिकरणं बहुव्रीहिः व्यधिकरणं बहुव्रीहिः इति द्वयमस्ति खलु तथा अत्रापि समानाधिकरणम् इत्युक्ते नरः एव शार्दूलः समानाधिकरण्यमस्ति तादृशविग्रहवाक्यानि वयं तत्र दृष्टवन्तः अत्र यदस्ति तद् व्यधिकरणबहुव्रीहिः एतादृशाः अपि समासः भवितुम् अर्हति भेदः सः एव अस्ति समानाधिकरणं व्यधिकरणम् इत्येव भेदः किन्तु समानाधिकरण व्यधिकरण वर्गीकरणं बहुव्रीहि समासे एव पाठितं किन्तु कर्मधारये तत्तु न पाठितं कुत्रापि अच्छा मूलस्तम्भः इत्यत्र खलु न तत्र न पाठितमिति नास्ति खलु कर्मधारयः विशेषविशेषस्यैव भवति खलु कर्मधारय समासे कस्मिन् पुस्तके अपि समानाधिकरण कर्मधारयः व्यधिकरण कर्मधारयः इति न दत्तम् केवलं बहुव्रीहि समासे एव तत् भेदः पाठितः अस्तु अत्र एवम् एकवारं पश्यन्तु त्रैलोक्यरूपस्य नगरस्य आरम्भे मूलस्तम्भः इव आचरति इति कश्चन शब्दः दत्तः अस्ति
तर्हि अत्र बहुव्रीहिसमासः एव स्यात्। एतदेकवारं समासनाम अहम् एकवारं परिष्कृत्य पुनः वदामि। हाँ महोदय। कर्मधारयः वा अथवा बहुव्रीहि वा इत्यत्र ममापि स्पष्टता इदानीं सन्देहः अस्ति। आचरति इत्यस्ति, तत् कथं समासविग्रहवाक्यं भवितुमर्हति तदेकं दृष्ट्वा वदामि। हाँ महोदय। आरम्भः अत्र कस्मिन् भावे कस्मिन् अर्थे प्रयुक्तः महोदय? आरम्भे नगरस्य त्रैलोक्यनगरस्य आरम्भे आरम्भः किमपि? ఆరంభం అంటే ఆరంభము అని మొదలు అని కాదు, ప్రథమ స్థానము అంటే ఎక్కడైతే త్రైలోక్య మూడు మొదలవుతాయో అంటే మధ్యస్థానము అనే అర్థంలో. ఆరంభ ఇత్యుక్తే ఎత్ర ఆరంభः భవతి ఇత్యర్థः. యథా నగరస్యాపి మూలస్తంభः కుత్ర భవతి ఇత్యుక్తే నగరस्य మధ్యभागे इति अर्थः. वृक्षस्य आरम्भे इति वयं वदामः इत्युक्ते वृक्षस्य मूले यत्र आरम्भः अस्ति मूलं ततः इति भावः. धन्यवादः. भगिनी वदतु. మహోదయ, ఇక్కడ మూలస్తంభ ఇవ ఆచరతి యహ సహ అని వస్తుంది కదా బహురీ అయితే, అప్పుడు ప్రథమ విభక్తి సందర్భంలోనూ అది తత్పురుష అయిపోతుంది అని రూల్ ఉంది కదా, ఆ ప్రకారంగా ఏమైనా అయిందంటారా ఇలాగా? एकवारम् अहं तत् सामान्यतः बहुव्रीहि स्यात् अत्र, यतः मूलस्तम्भः इति तत्पुरुषं स्वीकुर्मः चेत् उत्तरपदप्रधानः भवेत्. मूलस्तम्भः इत्यर्थः स्यात्, किन्तु मूलस्तम्भसदृशः शिवः इत्यर्थः अस्ति. तर्हि अन्यपदार्थः एव प्रधानः जायमानः अस्ति, तर्हि प्रायः बहुव्रीहिसमासः एव स्यात्. स्तम्भस्य वयं नमस्कारं न कुर्मः खलु, स्तम्भसदृशः यः अस्ति तं शिवं प्रणमामि इत्यर्थः. इत्युक्ते स्तम्भस्य अर्थः शिवे गतः, नाम अन्यपदार्थप्रधानः जातः अस्ति. अन्यपदार्थप्रधानः चेत् बहुव्रीहि एव स्यात्, कर्मधारयोपि न स्यात्. किन्तु कर्मधारयेपि किं भवति, उपमानम् उपमेयमिति कारणेन अर्थानां भेदः अपि किञ्चित् भवति. नरः शार्दूलः इव इत्युक्ते पूर्वपदं प्रधानं भवति तत्र वस्तुतः नरशार्दूलः इत्यत्र. अतः एतत् समासनाम विषये अहं किञ्चित् पुनः दृष्ट्वा वदिष्यामि. अन्यः कोऽपि प्रश्नः अस्ति మహోదయ? మూలస్తంభాయ శంభవే రెండు ఒకటే విభక్తిలో ఉన్నాయి కదా మహోదయ? సత్యం. ఒకటి విశేషణము ఒకటి విశేషము అనుకుంటే రెండు కలవలేదు కాబట్టి అక్కడ సమాసం ఎక్కడొచ్చింది మహోదయ? అమ్మా, ఇందులో 4 పదాలు ఉన్నాయి శ్లోకంలో స్పష్టంగా. మళ్ళీ ఇంకోసారి వింటున్నాను చెప్పేది. 4 పదాలలో ఒకటి నమః, తుంగశిరః అనేటువంటిది ఒక పదము, అలాగే రెండవ పదము, చివరిది శంభవే. 4 పదాలు. శంభవేకి సమాసము లేదు, సమాసం ఉందని నేను చెప్పలేదు. శంభవేకి విశేషణం ఏమిటంటే స్తంభాయ, సోన్సో స్తంభాయ, మూలస్తంభాయ ఒక విశేషణము, తుంగశిరశ్చుంబి చంద్ర చామర చారవే అనేటువంటి రెండవ విశేషణం, 4వ పదం నమః. సో సమాసం ఎక్కడ ఉంది అంటే తుంగశిరశ్చుంబి చంద్ర చామర చారవే దాకా ఒక సమాసము, అంటే 4-5 సమాసాలు. రెండవ పాదంలో స్తంభాయ దాకా రెండవ సమాసము. నేను ఎక్కడేమంటున్నాను, మూలస్తంభాయ నమః అన్నప్పుడు స్తంభానికి మనం నమస్కరించము. ఎవరికి నమస్కరిస్తాము? శివుడికి. ఆ శివుడు ఎటువంటి వాడంటే స్తంభము వలె ఉన్నవాడు. ఏ విధంగా అయితే స్తంభం కాపాడుతుందో అటువంటి రక్షణ గుణాలు కలిగిన శివునికి నమస్కరిస్తున్నాం. సో స్తంభాయ అన్న చోట ఇదే అర్థం తీసుకోవాలి, శివుడు అని అర్థం తీసుకోవాలి. అంటే స్తంభాన్ని తీసుకోవట్లేదు. సో స్తంభాయ అన్న చోట అన్య పదార్థ ప్రధానము శివుడు అనే అర్థం వస్తుంది. కాబట్టి బహువ్రీహి సమాసము అని నేను చెప్పిన సమాసం. అర్థమైందమ్మా? అర్థమైంది మహోదయ. किञ्चित् मध्ये मध्ये भवन्तः स्वकीयकार्येषु व्यापृताः सन्ति इति मम चिन्तनं मध्ये मध्ये जायमानमस्ति. यतः मध्ये अकस्मात् एकं प्रश्नं पृच्छन्ति यस्य समाधानं निमेषद्वयपूर्वम् अहम् उक्तवान्. अहं न अवगतवती महोदय. चिन्ता न. इदानीं वयं तं समासपाठं त्यक्त्वा, यथा इदानीमेव 7:00 जातं, नूतनपाठं. तत्र एकत्रैव समस्या अस्ति, बहुव्रीहिसमासः वा
अथवा एका भगिनी उक्तवती तत्पुरुषः भवेत् इति उक्तवती, तद्वा कर्मधारयः वा, एतत् त्रयमपि अहं निश्चित्य अग्रिमकक्षायां पुनः अहं श्रावयिष्यामि। अस्माकम् इदानीम् अभ्यासः अस्ति, पाठः अस्ति पुटसङ्ख्या 168, कर्मण्येवाधिकारस्ते इति। तत्र विषयः अस्ति कारकं। कारकम् इत्युक्ते करोति क्रियां निर्वर्तयति इति कारकं। करोति क्रियां निर्वर्तयति इति कारकम्। एकं वाक्यं यदा भवति तत्र मुख्यक्रियापदम् एकं भवति। तत् कार्यं कर्तुं विभिन्नजनाः विविधानि कार्याणि कुर्वन्ति। इत्युक्ते गच्छति, तत्र कश्चन स्वयं गच्छति, रामः गच्छति, रामः ग्रामं गच्छति, तर्हि ग्रामं कर्मपदं। रामः यानेन गच्छति, तत्र यानं किं भवति? करणं भवति। करणं भवति। रामः पठनाय गच्छति, पठननिमित्तं गच्छति इति। एवमेव अहं भिक्षुकाय फलं ददामि इत्यत्र भिक्षुकः कः भवति? पञ्चमी कर्ता, चतुर्थी विभक्ति, सम्प्रदानमिति भवति। एवमेव कुत्र ददामि इति प्रश्नः भवति। किं, कुत्र, कति, कदा, कुतः इति सप्तविभक्तिषु క్రియయా సహ సంబద్ధాన్ని కతిచన ఉంది. అంటే ఆ పని చేయడానికి ఈ 6 రకాలవి ఉపయోగపడతాయి. ఏంటి? కర్త, కర్మ, కరణం, సంప్రదానం, అపాదానం, ఆధార, అధికరణం. ఈ 6 కారకాలు క్రియ నిర్వహించడంలో తమ తమ వంతు పాత్రను పోషిస్తాయి. యథా పాత్రే అన్నం పచామి, यदि पात्रं नास्ति अन्नस्य निर्माणं न भवति खलु, तर्हि आधारः अपि पाकस्य मुख्यभूतं कार्यम्. अहं पचामि कर्ता, अहम् अन्नं पचामि अन्नं कर्म. यदि कर्म अभीष्टं नास्ति तर्हि किं पचति सः? किमपि न पचति. जलेन अन्नं पचति अथवा अग्निना अन्नं पचति, साधनमपेक्षितम्. एवं 6 विभक्तयः किं, कं, केन, कस्मै, कस्मात्, कस्मिन् इति 6 कारकाणि क्रियानिर्वहणे मुख्यानि भवन्ति. अतः कारकम् इति वयं वदामः. तस्य अर्थः अस्ति, आवश्यकं चेत् लिखन्तु. कारकम् इत्युक्ते करोति, क्रियां निर्वर्तयति इति कारकं. కరోతి అంటే చేస్తుంది. ఏమిటి? క్రియను. ఆ వాక్యంలో ఉన్నది, అంటే పూర్ణ విరామం తర్వాత దానికి ముందర వాక్యంతో సంబంధం లేదు, అందులో ఉన్నటువంటి వాక్యంలో ఉన్నటువంటి క్రియను నిర్వహించే వాటికి కారకము అని పేరు. వాటిని మనం విభక్తుల్లో చూపిస్తుంటాం. మరి అన్ని క్రియను నిర్వహించేటువంటి విభక్తులే అయితే కారకమని ప్రత్యేకంగా ఎందుకు చెప్పచ్చు అంటే, కొన్ని విభక్తులు క్రియతో సంబంధం లేకుండా సాక్షాత్తు వస్తాయి. ఉదాహరణార్థం అయోధ్యాయాః రాజా దశరథः इति वाक्यम्. अत्र क्रियापदं किमस्ति? नास्ति अत्र. अस्ति इति स्वीकुर्मः. अयोध्यायाः राजा दशरथः अस्ति. कः अस्ति? दशरथः. दशरथः अत्र कर्तृपदं. तर्हि वयं क्रियापदस्य उपरि प्रश्नं कुर्मः चेत् कः करोति, किं करोति, केन करोति, कस्मै करोति, एतेषाम् उत्तराणि कारकाणि भवन्ति. इदानीम् अयोध्यायाः इति प्रश्नस्य उत्तरं किम्? उत्तरस्य प्रश्नः कः? पुनः पृच्छामि, मళ్ళీ చెప్తాను. अयोध्यायाः राजा दशरथः रथेन, अयोध्यायाः राजा दशरथः रथेन द्वारकां गत्वा तस्मै रामाय, कृष्णाय, इन्द्राय, क्षम्यताम्, एतत् स्वीकुरु. अयोध्यायाः राजा दशरथः स्वर्गं गत्वा इन्द्राय स्वर्गं दत्तवान् इति वाक्यं स्वीकुर्वन्तु.
इदानीम् अत्र प्रश्नः भवन्ति कः दत्तवान् दशरथः किं दत्तवान् इन्द्रं स्वर्गं इन्द्राय दत्तवान्। इन्द्राय किं दत्तवान् स्वर्गं स्वर्गं कस्मै दत्तवान् इन्द्राय इन्द्राय किं कृत्वा गत्वा इति वदति केन गत्वा। गतवान् सः रथेन रथेन गतवान् इदानीं प्रश्नः रथेन। अस्ति अयोध्यायाः इति प्रश्नस्य उत्तरस्य प्रश्नः कः कस्याः कस्याः राजा అక్కడ క్రియాపదం ఏముంది अस्ति गत्वा కస్యాः రాజా దశరథः అయోధ్యాయాः రాజా అయోధ్య క్రియాపదం దత్తవాన్ అనేటువంటి దాంట్లో దశరథుడికి స్వర్గానికి రథానికి ఇంద్రుడికి సంబంధం ఉంది డైరెక్ట్గా ఎవరికి ఇచ్చాడు ఎప్పుడు ఇచ్చాడు ఎక్కడిచ్చాడు ఎవరిచ్చారు ఏమిచ్చాడు అనేటువంటిది ఇచ్చాడు అనే దానికి సంబంధము ఈ ఆరిటికి ఉంది అంటే ప్రథమ ద్వితీయ తృతీయ చతుర్థి పంచమి సప్తమి అయోధ్యాయాః రాజా దశరథః అనే వాక్యంలో దత్తవాన్ అనేటువంటి క్రియాపదానికి అయోధ్యకు సంబంధమే లేదు ఉన్నదా ఏమైనా సంబంధం దశరథుడికి దత్తవానికి ఉన్నది కానీ అయోధ్యకి దానానికి సంబంధమే లేదు అయోధ్య ఎక్కడో ఉంది రాజు స్వర్గానికి వెళ్ళి ఇచ్చొచ్చున్నాడు సో షష్ఠీ విభక్తి కారకం అవ్వదు అలాగే ఉపపద విభక్తులు కూడా కారకాలవ్వవు రామః సీతాం వినా న జీవతి కः न जीवति रामः इदानीं सीताम् इति पदस्य क्रियापदस्य साक्षात् सम्बन्धः अस्ति वा विना इति पदमार्गेण अस्ति सम्बन्धः रामः कां विना न जीवति इति प्रश्नः न तु सीताम् इति साक्षात् प्रश्नः नास्ति क्रियापदस्य साक्षात् सम्बन्धः नास्ति सम्बन्धः विना इति पदयोगेन अस्ति सहयोगेन अस्ति एवं परितः योगे द्वितीया भवति बालाः सन्ति कृष्णं परितः अక్కడ కృష్ణం అనేటువంటి విభక్తి సంతి అనేటువంటి దానికి సంబంధము పరితః అనేటువంటి వేరే ఒక శబ్దము వలన వచ్చింది దాన్ని ఏమంటాము ఉపపదము ద్వారా వచ్చిన విభక్తి ఉపపద విభక్తి అంటే విభక్తులు సాక్షాత్ క్రియా సంబంధం ద్వారా వస్తే వాటికి కారకము అని వేరే ఒక పదము ద్వారా వస్తే దాన్ని ఉపపద విభక్తి అని అనాలి సో విభక్తి అనేది రెండు రకాలుగా వస్తుంది ఉపపద విభక్తి कारक विभक्ति इति अनयोः मध्ये भेदः अत्र प्रश्नः अस्ति वा कस्यापि न महोदय तर्हि तस्मिन् विषये वयमद्य पठामः अस्तु क्रमशः इदानीं शिवरामः कश्चन छात्रः परीक्षायां राज्ये प्रथमं स्थानं प्राप्तवान् तम् अभिनन्दति कश्चन पत्रकारः तयोः साक्षात्कारः अत्र आसीत् एतत् सम्भाषणं सावधानं पठत अत्र साक्षात्कारः इत्युक्ते यदा दूरदर्शनेषु साक्षात्कारः परस्परं भवति तदा इण्टर्व्यू एकः द्वितीयस्य इण्टर्व्यू कुर्वन् अस्ति उद्योगार्थं नास्ति किन्तु तस्य विषये ज्ञानार्थं यद् दूरदर्शने इण्टर्व्यू भवति तत् साक्षात्कारः पत्रकारः पृच्छति भोः शिवराम अभिनन्दनं भवान् लघुतमे ग्रामे दुर्गापुरे पठन् दशम्याः कक्ष्यायाः परीक्षायां समग्रस्य राज्यस्य छात्रेषु सर्वप्रथमस्थानं प्राप्तवान् भो शिवराम अभिनन्दनं भवान् लघुतमे ग्रामे दुर्गापुरे पठन् दशम्याः कक्षायाः परीक्षायां समग्रस्य राज्यस्य छात्रेषु सर्वप्रथमस्थानं प्राप्तवान् केषु सर्वेषु छात्रेषु इति एकं वदतु किं भवता तत् प्रतीक्षितम् आसीत् वा भवान् पूर्वमेव तस्य प्रतीक्षाम् अहम् एतत् प्राप्नोमि इति चिन्तयन् आसीत् वा इति प्रश्नः तदानीं सः पुनः वदति नैव यतः
अस्माकम् अधिकारः जीवने फलस्य अपेक्षां विना कार्यं करणीयम् इति अस्माकम् अध्यापकाः सर्वदा बोधयन्ति। तदेव वदति किं कर्मण्येवाधिकारस्ते इति मा फलेषु कदाचन इति अस्माकं विद्यालयस्य ध्येयवाक्यम् अपि अस्मान् तत् स्मारयति। साधु साधु भवतः यशः श्लाघनीयं, यशः नपुंसकलिङ्गे अतः श्लाघनीयम् इत्यपि नपुंसकलिङ्गे। भवता एतत् कथं सम्पादितं? शिवरामः वदति मम यशसि मदपेक्षया अन्ये एव अधिकं कारणीभूताः सन्ति इति अहं चिन्तयामि। नाम अहं फलं प्राप्तवान्, किन्तु कारणं तत्र अहम् एकः न, अपि तु बहवः सन्ति इति सः वदति। एवं सति यशसि तु भवान् एकः एव कारणं खलु? न तदा पृच्छति, न भवान् परिश्रमं कृतवान्, परीक्षां कः लिखितवान्? शिवरामः। पठनं कः कृतवान्? शिवरामः। चिन्तनं स्मरणं तस्मिन् विषये बहु परिश्रमं कः कृतवान्? शिवरामः एव। भवान् परिश्रमेण पठितवान्, परीक्षायां सम्यक् लिखितवान्, एवं सति यशसि तु भवान् एकः एव कारणं खलु इति न महोदय। एतादृशयशः प्राप्तौ त्रयः अंशाः कारणीभूताः इति अस्माकम् अध्यापकाः बोधयन्ति। किं तत्? के ते त्रयः अंशाः? ते सन्ति परीक्षासज्जता, परीक्षालेखनम्, उत्तरपत्रमूल्याङ्कनप्रक्रिया च। एतादृशपरीक्षाः यदा भवन्ति तत्र त्रीणि सोपानानि भवन्ति। एकवारं परीक्षायाः पूर्वसिद्धता, सम्यक् सिद्धतां कृतवान् किन्तु परीक्षां सम्यक् न लिखितवान्, प्रयोजनं नास्ति। किन्तु परीक्षालेखनमपि सम्यक् जातम्, उत्तरपत्रमूल्याङ्कनं सम्यक् न जातं, तदानीमपि उत्तमं नास्ति। लेखनं सम्यक् जातं, मूल्याङ्कनं सम्यक् न जातं, सम्यक् जातं, किन्तु सः सिद्धतामेव सम्यक् न कृतवान्। యథేష్టం చదివిన దానికన్నా ఎక్కువ రాసొచ్చాడు కానీ పూర్తిగా చదవలేదు ఇది న్యూనత अस्ति तर्हि सिद्धतापि अपेक्षते लेखनमपि सम्यक् भवेत् मूल्याङ्कनमपि सम्यक् भवेत् एतेषु उत्तरपत्रमूल्याङ्कनप्रक्रिया तु अस्मत् अधीना नास्ति पत्रकारः सर्वैः ज्ञातः एव विषयः एषः एतं विषयं वयं सर्वे जानीमः एकः 99 मार्क् प्राप्नोति एकः 70 मार्क् भवति एकः फेल् भवति रिवाल्यूशन् मध्ये पुनः सः बहुजनाः बहून् भिन्नान् अङ्कान् एव प्राप्नुवन्ति 85% जनाः पूर्वं 10 अङ्कान् प्राप्तवान् सः अनन्तरपरीक्षां 90-80 प्राप्तुं शक्नोति नाम मूल्याङ्कनप्रक्रियायाम् అంటే టైప్ చేసేటప్పుడు 78 వేయాల్సింది 18 వేశారు తప్పు వస్తుంది ఇటువంటి చిన్న చిన్న దోషాల ద్వారా తక్కువ మార్కులు వచ్చిన వాళ్ళు ఎక్కువ మార్కులు రావాల్సిన వాళ్ళు కూడా తక్కువ రావడం జరుగుతుంది ఇత్యాదికం సహ వదన్నస్తి ఏతం విషయం జానీమः एव खलु परीक्षा सज्जता तु भवता एव कृता खलु मूल्याङ्कनं कथमपि इतस्ततः भवति तद्वयं जानीमः किन्तु सज्जता लेखनं भवता एव कृतं खलु तदा वदति यद्यपि तथा दृश्यते तथापि तत्र बहूनां साहाय्यम् आसीत् यथा शिक्षकाः आवर्षं प्रीत्या बोधितवन्तः पठितुं प्रेरितवन्तः मार्गदर्शनं कृतवन्तः मम सहाध्यायिनः अपि मया सह पठितवन्तः शिक्षकाः मार्गदर्शने प्रमुखाः किन्तु मिलित्वा तत्र लक्ष्यप्राप्तौ सहछात्राणामपि सहयोगः अत्यन्तम् आवश्यकः सहाध्यायिनः अपि मया सह पठितवन्तः यदा प्रश्नाः भवन्ति तदा चर्चां कृतवन्तः मध्ये मध्ये क्रीडां कृतवन्तः उत्साहं रक्षितवन्तः क्रीडाद्वारा किं भवति यत् लक्ष्यं स्वीकृत्य पठन्तः स्मः तस्य उत्साहं रक्षन्ति तत् मम गृहीयाः अपि पठनानुकूलं सन्तोषकरं च वातावरणं कल्पितवन्तः परीक्षायाः पूर्वं मासद्वयं दूरदर्शनं केनापि न प्रवर्तितमेव दूरदर्शनम् अहमेव न दृष्टवान् इति न मम परीक्षाकारणेन गृहजनाः सर्वेपि दूरदर्शनं त्यक्तवन्तः इति विशेषः अस्ति अहं तु
कञ्चित् परिश्रमं कृतवान् इति तु सत्यम्। अग्रे प्रशंसनीयाः भवतः शिक्षकाः, सहपाठिनः, गृहसदस्याः, गृहीयाः च। साधु। द्वितीयः अंशः अस्ति परीक्षालेखनं। अस्तु, सिद्धतायाम् एते सर्वे हि सहभागिनः, किन्तु परीक्षालेखनं तु भवानेव कृतवान्, तर्हि भवतः एव सम्पूर्णश्रेयः खलु इत्युक्ते न श्रीमन्। परीक्षालेखनेपि बहूनां साहाय्यम् आसीत्। कथं? सः वदति, आम्, परीक्षादिने विद्यालये कर्मकराणां परीक्षानिर्वाहकाणां च साहाय्यं प्राप्तं। यदि तत्र सम्यक् व्यजनं चालितं, वायुः आसीत्, प्रकाशः आसीत्, जलमाशं चेत् जलं दत्तवन्तः, तादृशं साहाय्यं कृतवन्तः, अतः तेषामपि सहयोगः आसीत्। यदि वायुः न भवति परीक्षां सम्यक् लेखितुं न शक्नोमि, अथवा भिन्नभिन्नकारणानि भवन्ति। प्रकाशः न स्यात्, टेबल् सम्यक् न स्यात्, कोलाहलः स्यात् बहिः, एतत् सर्वं विना सम्यक् व्यवस्थां कृतवन्तः। कथं वदति? कर्मकरैः परीक्षाप्रकोष्ठानां स्वच्छता कृता, आसनव्यवस्था च कल्पिता, परीक्षानिर्वाहकैः प्रश्नपत्रिकाः उत्तरपत्रिकाश्च समयवितीर्णाः। परीक्षासमये एकैकः क्षणः अपि महत्त्वपूर्णः आसीत्। समये उत्तराणि स्फुरितानि, अहम् उत्तरपत्रिकां सम्यक् लिखितवान् इत्येषः भगवतः अनुग्रहः एव। पुनः वदति, भवान् परीक्षायां यशस्वी अस्ति। एतादृशेन चिन्तनेन जीवनेपि यशस्वी भविष्यति। नाम विद्या ददाति विनयम् इति वाक्यस्य दर्शनमत्र अभवत्। अतः सः वदति, भवान् विनयी अपि अस्ति। परीक्षायाम् उत्तमाङ्कान् प्राप्य उत्तमं स्थानं प्राप्तवान्, यशः प्राप्तवान्। तथैव यदि एतादृशमेव जीवनं भवान् करिष्यति, विनयजीवनं, तर्हि इतोपि भवतः विकासः भवति। अतः अभिनन्दनम् इति उक्तवान्। तदा धन्यवादम् उक्तवान् सः। इदानीं पत्रकारः प्रधानाचार्यम् उद्दिश्य वदति, भवान् धन्यः, यतः भवदीयाः अध्यापकाः छात्रान् सम्यक् बोधयन्ति, पठने चिन्तने च तान् प्रेरयन्ति। भवान् शुभावसरेऽस्मिन् ज्ञानामृतपूर्णैः वचनैः अनुगृह्णातु, भवान् अस्माकं मार्गदर्शनं करोतु इति पत्रकारः तं प्रार्थितवान्। तदा अध्यापकः वदति, अन्यत् किं वदामि, किम् अन्यत् वदामि? अस्माकं विद्यालयस्य ध्येयवाक्यं यत्र अस्ति तं गीताश्लोकमेव उदाहरामि। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगः अस्तु अकर्मणि। भवतः बुद्धिः कर्मणि एव भवतु। भवतः अधिकारः, चिन्तनं, दृष्टिः, व्यवहारः, अधिकारः कुत्र भवतु? कर्मणि। अहं कर्म कृतवान् अतः फलं प्राप्तव्यम् इति चिन्तनं न करोतु। कर्मणि एव अधिकारः ते मा फलेषु कदाचन मा कर्मफलहेतुः भूः। कर्मफलस्य हेतुः नाम तत् प्राप्तुं यत् कर्म करोति सः तादृशः व्यक्तिः जनः भवान् न भवतु। न ते అకర్మణి సంగః. అకర్మణి ఇత్యుక్తే పనులు వదిలిపెట్టేసి కూర్చోవడం. तादृश अकर्मणि भवतः संगः मोहः अथवा संपर्कः न भवतु इति सामान्यतया गीताश्लोकस्य अर्थः. विशेषार्थं वयं गीताप्रवेशद्वितीयभागे पठामः एव. अस्तु, अत्र एतावत्पर्यन्तं यत् पठितं तत्र प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति. महोदय, कारणीभूताः पदस्य रूपं किं? समस्तपदं वा चेत् विग्रहवाक्यं किं? कारणीभूताः सप्तमचरणे सम्यक्. तत्र एकः च्वि इति कश्चन प्रत्ययः अस्ति. अकारणं कारणं भवति, कारणी भवति इति वाक्यं सामान्यतया. तस्य अन्यानि उदाहरणानि वदामि. अस्पष्टं विषयम् अध्यापकः स्पष्टतया पाठयति, तदा विषयः किं भवति? स्पष्टं भवति, स्पष्टीभवति. एकः प्रयोगः अस्ति.
अध्यापकः किं करोति? स्पष्टीकरोति। उत्तमः जनः उत्तमवचनानि साक्षात् वदन्ति। दुष्टजनाः अस्माकं वचनानि अन्यत्र किं कुर्वन्ति? वक्ररूपेण प्रतिपादयन्ति। अतः अस्माकं वचनानि ते किं कुर्वन्ति? वक्रीकुर्वन्ति, वक्रीकरोति। वस्त्राणि क्षालयामः वयम्, अनन्तरं किं कुर्मः? पुटीकुर्मः। अत्र सर्वत्रापि च्वि इति कश्चन प्रत्ययः अस्ति। नाम अपुटं, మడత పెట్టనటువంటి వస్తువును మడత పెట్టే విధంగా చేయడం. అపుటం పుటం కరోతి ఇది పుటీకరోతి. అస్పష్టం స్పష్టం కరోతి ఇది స్పష్టీకరోతి. కారణం కానటువంటి దానిని కారణంగా చెప్తున్నాము, దాన్ని కారణీభూతాః. అకారణీభూతాः ఏవ అకారణం భవంతి ఏ తే కారణీభూతాः భవంతి. అంటే కారణం వాళ్ళు మనకి ప్రత్యక్షంగా కనబడట్లేదు, కానీ మనం ఏం చెప్తున్నాము? వాళ్ళే దీనికి కారకులు అని వారి యందు మనం ఆరోపిస్తూ ఉన్నాము. ఇత్యర్థే సర్వత్రాపి చ్వి ఇది కశ్చన ప్రత్యయः భవతి. తత్ర ఉదాహరణమేతదేవ అకారాంతः శబ్దः ఈ రూపేణ పరివర్తతే. యథా ఇతోపి వదామి. సీతా రావణం తృణः ఇవ పశ్యతి. తదనీం పదం భవతి తృణీకరోతి. सीतायाः पुरतः रावणः तृणीभवति अथवा तृणीभूतः अस्ति इति शब्दः. नाम सा तृणः नास्ति, अतृणः, किन्तु तत्र कीदृशः गुणः आरोप्यते इत्युक्ते तृणरूपगुणः आरोप्यते इत्यर्थे तृणीभूतः. अतृणः तृणः भूतः तृणीभूतः इति तत्र उपपदसमासः प्लस च्वि इति कश्चन प्रत्ययः. एतद्वयम् अस्माभिः स्मर्तव्यमस्ति. धन्यवादः महोदय. एतादृश उदाहरणानि बहूनि सन्ति. वक्रीकरोति, त्रुटि नास्ति, तृणीकरोति, पुटीकरोति, वक्रीकरोति, एतादृशपदानि भवन्ति. भूतः इत्यपि तत्र प्रसिद्धमेव अस्ति. तृणीभवति, तृणीभूतः. अशुद्धं शुद्धं करोति, शुद्धीकरोति. एतादृशवाक्यानि. रामः मौक्तिकहारं दत्तवान्. मौक्तिकहारः आञ्जनेयाय तृणीभूतः, गड्डिपरकतो समानंगा అయిపోయింది इत्यर्थे सः प्रयोगः भवति. उपपदसमासः अनन्तरं च्वि इति प्रत्ययः इति द्वयमपि अस्ति. सम्यक् अत्र स्पष्टता अस्ति? आं महोदय, धन्यवादः. च्वि महोदय प्रत्ययः च व इ च्वि. धन्यवादः. इदानीम् अभ्यासस्य आरम्भः. अन्यः कोऽपि प्रश्नः चेत् प्रष्टुं शक्नुवन्ति. अस्तु, इदानीम् एतानि वाक्यानि सावधानं पठत. एतानि वाक्यानि तत्र आसन्नेव, अत्र पुनः लिखितानि सन्ति. एतानि वाक्यानि सावधानं पठत. तत्रत्यानि विभक्तिरूपाणि परिशीलयत जागरूकतया. शिवरामः सर्वप्रथमस्थानं प्राप्तवान्. अत्र शिवरामः कर्तृपदं. किमर्थं? प्राप्तवान् इति क्रियायां रामः कर्ता अस्ति. अतः रामः शिवरामः कर्ता, प्राप्तवान् इति क्रिया. तत्र सर्वप्रथमस्थानं कर्मपदमस्ति. शिवरामः परीक्षायां सम्यक् लिखितवान्. लेखनस्य आधारः कः? परीक्षा. सः आधारः पत्रमपि भवितुमर्हति, परीक्षा अपि भवितुमर्हति. परीक्षा तु पृथक् न दृश्यते, पत्र एव भवति, किन्तु भावः कः अस्ति? परीक्षायाम् अहं लिखन् अस्मि इति भावे सप्तमी विभक्तिः भवति. तत्र आधारः सप्तमी. शिक्षकाः आवर्षं प्रीत्या बोधितवन्तः. सम्पूर्णं वर्षम् इत्यर्थे आवर्षम्. अत्र शिक्षकाः इति पदं किमस्ति? बहुवचने कर्तृपदम्. कर्तृपदमस्ति. सम्यक्. अग्रे
परीक्षायाः पूर्वं मासद्वयं दूरदर्शनं केनापि न प्रवर्तितमेव। अत्र मासद्वयं दूरदर्शनं केनापि न प्रवर्तितम् इति पदानि कारकाणि सन्ति। मासद्वयकालं यावत् इत्यर्थः। दूरदर्शनं न प्रवर्तितं, केन प्रवर्तितं, केनापि न प्रवर्तितं, कियताकालेन, मासद्वयकालं यावत् इति। कदा इति प्रश्ने पूर्वं, कस्याः पूर्वं, परीक्षायाः पूर्वमिति ఈ క్రియకు సంబంధము లేదు ఈ రెండు పదాలు. పూర్వం అనేటువంటిది అవ్యయము, ఆ అవ్యయాన్ని నిమిత్తం చేసుకుని పరీక్షాయాహ అనేటువంటి పంచమి విభక్తి ఉపపద విభక్తి, అంతేగాని కారక విభక్తి కాదు. సహాధ్యాయినః మయా సహ పఠితవంతః. సహాధ్యాయినః పఠితవంతః. కే పఠితవంతః? సహాధ్యాయినః. సహాధ్యాయినః పఠితవంతః ఇది వాక్యే ఎవరు చదివారు? విద్యార్థులు. విద్యార్థులు చదివారు. ఎవరితో కలిసి అనేటువంటి పదము సహా అనేటువంటి కారణము చేతనే మయా అనే పదం పఠితవంత అనే దాంట్లో అన్వయం చేస్తుంది. సహా అనే పదం లేకపోతే సహాధ్యాయన మయా పఠితవంత ఇది వాక్యం రాదు. అక్కడ తృతీయ విభక్తి రాదు. తృతీయ విభక్తి దేనివల్ల వచ్చిందంటే సహా అనే అవ్యయం ద్వారా. సహా అనే అవ్యయం క్రియాపదంతో సంబంధం ఉండడం ద్వారా మయా అనే తృతీయ వచ్చింది. ఆ తృతీయ విభక్తి సాక్షాత్ క్రియకు సంబంధం ఉండదు కాబట్టి ఉపపద విభక్తి. ఇది స్మర్తవ్యం. శివరామస్య పఠనే ఇచ్ఛా అస్తి. का आसीत्? इच्छा आसीत्. इच्छा कुत्र आसीत्? पठने. इच्छा कस्य? శివరామస్య. ఇందులో ఇచ్ఛ అనేటువంటి కర్తృ పదం, పఠనే అనేటువంటిది ఆధారము, శివరామ అనేటువంటిది సంబంధంలో ఉంది కాబట్టి అది ఉపపద విభక్తి అవుతుంది తప్ప కారక విభక్తి కాదు. స్పష్టం ఖలు? महोदय भवान् परिश्रमेण पठितवान्. कः पठितवान्? भवान्. अतः कर्तृकारकं. कथं पठितवान्? परिश्रमेण. अत्र परिश्रमः సాధనమస్తి. సాధనములు రెండు రకాలు. ఇచ్ఛా సాధనము ఉంటుంది, అంటే మానసిక సాధనాలు, శ్రద్ధయా, భక్త్యా, పరిశ్రమేణ, ఇవన్నీ భావవాచక శబ్దాలు. అక్కడ తృతీయ ఉంటుంది. హస్తేన, గ్రంథేన, యానేన అనేటువంటి ఫిజికల్ ఇన్స్ట్రుమెంట్స్ కూడా సాధనాలే. సో ఇక్కడ పరిశ్రమ అనేటువంటిది కూడా ఒక విధమైనటువంటి సాధనము, తృతీయ విభక్తి, కారకమే అవుతుంది. సర్వైః జ్ఞాతః విషయः ఏషः. అత్ర సర్వైః ఇతి పదం కిం పదం? కర్తృపదం వా కర్మపదం వా కిం పదం? कर्तृपदं महोदय. तृतीय विभक्ति अस्ति खलु. कर्तृपदं प्रथमायां भवति, परन्तु एतत् कर्मणि वाक्यमिति मन्ये. कर्मणि प्रयोगे कर्ता एव अत्र, किन्तु तत् तृतीया विभक्तो भवति. नाम कर्ता सर्वदा प्रथमा एव भवेत् इति नास्ति खलु. कर्मणि प्रयोगे कर्तृपदं प्रथमायां तृतीयायां भवति, कर्मपदं सर्वदा द्वितीयायां भवेत् इति नास्ति. कर्मणि प्रयोगे कर्मपदं प्रथमायां भवति. अतः विभक्ति आश्रित्य कर्ता कर्मक्रिया इति निर्णयः न, वाक्ये तस्य स्थानं किम् इत्याधारेण कर्ता वा कर्म वा अन्यत् किम् इति ज्ञातव्यम्. एतादृशेन चिन्तनेन शिवरामः जीवने यशस्वी भविष्यति. यशस्वी भविष्यति. कः? शिवरामः. कस्मिन्? स्वकीयजीवने. केन? चिन्तनेन. चिन्तनमु द्वारा इत्युक्ते चिन्तनं साधनमस्ति, भाववाचकः शब्दः. तृतीया विभक्तिः अस्ति अत्र, साधनमस्ति. दशमं वाक्यं कर्मणि एव अस्माकम् अधिकारः. अत्र अधिकारः इत्यस्य आधारः अस्ति कर्म यन्दे. अत्र कर्म आधारः अस्ति, अधिकरणम् अत्र सप्तमी विभक्तिः अस्ति. एतेषु कतिचन साक्षात् क्रियापदेन सह सम्बद्धाः सन्ति, तर्हि तानि कारकाणि भवन्ति. यानि पदानि साक्षात् क्रियापदं न भवन्ति, अन्यपदद्वारा क्रियापदेन सम्बद्धानि भवन्ति, तानि पदानि उपपदविभक्तिरूपाणि इति स्मर्तव्यमस्ति अस्माभिः. एतेषु वाक्येषु 16 अक्षरैः मुद्रितानि अन्या मुद्रितेषु शब्देषु अन्या विभक्तिः प्रयुक्ता. यथा
परीक्षायाः पूर्वं मासद्वयं दूरदर्शनं केनापि न प्रवर्तितम्। अत्र पूर्वशब्दस्य योगे पञ्चमी, न तु साक्षात् पञ्चमी विभक्तेः क्रियाया सह सम्बन्धः। अत्र पूर्वशब्दस्य योगे पञ्चमी अस्ति, सा उपपदविभक्तिः। पैन रासु तेषु अधोरेखाङ्कितयोः शब्दयोः विभक्तिः उपपदविभक्तिः। सः अध्ययनः मया सह पठितवन्तः। अत्र सः शब्दस्य योगे तृतीया विभक्तिः, मया इति रूपं सह योगे तृतीया। సాక్షాత్ క్రియాపదానికి సంబంధం లేదు, సహ అనే అవ్యయము కారణము చేత తృతీయ వచ్చింది కాబట్టి ఇది కేవల తృతీయ, సాధన తృతీయ न। अत्र मया सह पठति इति वाक्ये मया इति तृतीया विभक्तिः साधन तृतीया नास्ति, अपि तु सामान्य उपपदविभक्तिरूपेण तृतीया विभक्तिः अस्ति इति द्वयोः मध्ये भेदः। किमपि पदं, किमपि अन्यम् एकं पदं नाम क्रियापदं विना त्यक्त्वा अन्यदेकं पदं निमित्तीकृत्य या विभक्तिः द्वितीया, तृतीया, चतुर्थी, पञ्चमी, षष्ठी, सप्तमी विभक्तिः भवति सा उपपदविभक्तिः इत्युच्यते। क्रियापदेन सह सम्बद्धं यदस्ति तस्य किं नाम? कारकविभक्तिः इति नाम। अस्तु, इदानीं जानीत। पूर्वं पठितेषु अन्येषु 8 वाक्येषु स्थूलाक्षरिः नाम 10 द्वयम् उपपदविभक्तिरूपेण अस्ति, अन्य 8 कारकविभक्तिरूपेण पठितानि सन्ति। कारकं निमित्तीकृत्य प्रवृत्ता विभक्तिः कारकविभक्तिः। कारकम् అంటే कर्ता, कर्म, सम्प्रदानम्, अपादानम् इति निमित्तं कृत्य। अत्र कारकम् इत्युक्ते वयम् अर्थं ज्ञातवन्तः, करोति क्रियां निर्वर्तयति इति कारकम्। तस्य मैक् आन् अभवत्, पश्यन्तु एकवारं, प्रतिध्वनिः आगच्छति कृपया। हरि ओम्, धन्यवादः, महान् सन्तोषः। पुटसङ्ख्यां कोऽपि पृष्टवती अस्माकं, अस्तु त्यजतु, अग्रे गच्छामः। क्षम्यताम् एकवारम्। इदानीं कुत्र स्मः वयम्? उपरि महोदय एतानि वाक्यानि कारकं निमित्तीकृत्य या विभक्तिः भवति सा भवति कारकविभक्तिः इत्युच्यते। एतस्मिन् पाठे वयं कारकाणां ज्ञानं तस्य नियमादिकं च वयं पठामः। चषकः अस्ति इति वाक्यं। बालकः चषकं पश्यति, बालकः चषकेन पिबति, बालकः चषकात् जलं स्वीकरोति, चषके जलम् अस्ति। एतस्मिन् वाक्ये पदद्वयं बहुत्र अस्ति, एकं तु चषकः, द्वितीयं तु बालकः। किन्तु बालकः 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 इति द्वितीय, तृतीय, चतुर्थवाक्येषु बालकशब्दः समानां विभक्तिं प्राप्नोति। तत्र कारणं बालकः पश्यति, पिबति, कः पिबति? बालकः पिबति, स्वीकरोति, कः स्वीकरोति? बालकः स्वीकरोति इति त्रिषु वाक्येषु पश्यति, पिबति, स्वीकरोति इति क्रियाणां कर्ता अस्ति बालकः। एतेषां त्रयाणां पदानामपि कर्ता अस्ति बालकः अस्ति। अन्यवाक्यद्वये अस्ति, द्वितीये अस्ति इति वाक्य, पञ्चमवाक्येपि अस्ति इति क्रियापदे न तु बालकः बोधितः। प्रथमवाक्ये कः अस्ति? चषकः अस्ति। अन्तिमवाक्ये किं चषकः अस्ति वा? न, जलम् अस्ति। नाम क्रियापदेन भिन्नानि पदानि सूचितानि, अतः भिन्ना विभक्तिः अस्ति। प्रथमवाक्ये चषकः सूचितः, अतः चषके प्रथमा। द्वितीय, तृतीय, चतुर्थेषु पश्यति, पिबति, स्वीकरोति इति वाक्येषु बालकः पश्यति, पिबति अपि बालकः, स्वीकरोति अपि बालकः, अतः बालकः कर्तृपदं प्रथमा विभक्तिः। पञ्चमवाक्ये अस्ति इति चषकं न सूचयति, जलं सूचयति, जलस्य आधारः चषकः अस्ति। इदानीं द्वितीयविधं चिन्तनं कुर्मः।
चषकः इति पदं पञ्चसु वाक्येषु अस्ति, किन्तु विभिन्नाः विभक्तयः सन्ति। प्रथमवाक्ये प्रथमा विभक्तिः, द्वितीये द्वितीया विभक्तिः, तृतीयवाक्ये तृतीया विभक्तिः, चतुर्थवाक्ये पञ्चमी विभक्तिः, पञ्चमवाक्ये षष्ठी विभक्तिः। किमर्थं तथा इत्युक्ते क्रियापदस्य आधारेण चषकस्य स्थानं परिवर्तते। अस्ति इति प्रथमवाक्ये चषकं सूचयति, अतः चषकः अस्तित्ववान् इति कर्तृकारकं। किन्तु पश्यति इति क्रियावाक्ये पश्यति इति क्रियापदं तत्र कर्ता अस्ति बालकः न तु चषकः, अतः बालके प्रथमा चषके प्रथमा नास्ति। किन्तु दर्शनस्य इच्छा कुत्र अस्ति? बालके, चषके। अतः यदि इष्टम् अस्ति तत् कर्म भवति। पठति, किं पठति? ग्रन्थं पठति। पश्यति, किं पश्यति? पुस्तकं पश्यति। अस्मिन् वाक्ये सः जलं पातुम् इच्छति, अतः चषकं पश्यति। चषके तस्य इच्छा अस्ति, दृष्टिः अस्ति। चषकम् इति कर्मपदं। किं तृतीयवाक्ये तथा अस्ति वा? न, तृतीयवाक्येपि क्रियापदं परिवर्तितं, पिबति इति। तर्हि पानार्थं चषकः कर्म न भवति। किं पिबति सः? जलं पिबति, दुग्धं पिबति, फलरसं पिबति, तानि कर्मपदानि भवन्ति। चषकं तु न पिबति, किन्तु पानार्थं चषकं किं भवति? साधनं भवति। अतः चषकेन पिबति इति साधने तृतीया विभक्तिः आगता अस्ति। पञ्चमं वाक्यं स्वीकरोति इति वाक्ये किं स्वीकरोति इत्युक्ते जलं स्वीकरोति। अत्र कर्मपदं जलम् अभवत्। कः स्वीकरोति? बालकः स्वीकरोति। किन्तु बालकः कस्मात् जलं स्वीकरोति इत्युक्ते चषकात्, चमसेन चषकात् जलं स्वीकरोति इति वाक्ये తీసుకోవడంలో చషకము నుండి ఆ కర్మని మనం చషకాన్ని నుంచి వేరు చేస్తున్నాం కాబట్టి వియోగే అపాదానే పంచమీ విభక్తి భవతి. కానీ తీసుకోవడంలో చషకము యొక్క పాత్ర కూడా ఉన్నది. నీళ్లు తీసుకోవడానికి అప్పటిదాకా ఆధారమైనటువంటి నీటి గ్లాసు నుండి తీసుకుంటున్నాం కాబట్టి నుండి అనేటువంటిది కూడా ఆ క్రియ నిర్వహణలో తీసుకోవడంలో ఉంటుంది. यदि चषकः न भवति, तत्र जलं न भवति, तर्हि चषकात् इति पञ्चमी न भवति, जलस्य स्थानमासीत्। अतः तत्रापि कारकम् अपादानकारकं कारकविभक्तिः अस्ति. अन्तिमं पश्यामः. अत्र अस्ति इति क्रियापदं किमस्ति? जलमस्ति. जलस्य आधारः कः? चषकः. आधारे सप्तमी विभक्तिः भवति इति चषके इति सप्तमी विभक्तिः भवति अस्माकम्. इदानीं कृपया एकक्षणं मम वचनं श्रूयते वा? आं महोदय. आं महोदय. अनन्तरं वाक्यमस्ति एतेषु वाक्येषु चषकशब्दे नाना विभक्तयः प्रयुक्ताः सन्ति. चषकः एकः एव शब्दः, किन्तु क्रियापरिवर्तनेन चषकस्य स्थानं परिवर्तितमस्ति. अस्तु. कथम् इति एकवारं भवन्तः द्रष्टुं शक्नुमः. कथं? ताः सर्वाः अपि कारकविभक्तयः एव सन्ति. प्रथमा, द्वितीया, तृतीया, पञ्चमी, षष्ठी. श्रूयते खलु मम वचनं? आं महोदय. हरि ओम्. आं महोदय, आं महोदय, श्रूयते महोदय. प्रथमे वाक्ये चषकः कर्तृकारकं, द्वितीये कर्मकारकं, तृतीये करणकारकं, चतुर्थे अपादानकारकं, पञ्चमे अधिकरणकारकं. कारकभेदात् विभक्तिभेदः. यदा यदा क्रियायां तस्य स्थानं परिवर्तते तदनुसारं विभक्तिः अपि परिवर्तते. यथा कश्चन पुरुषः गृहे पिता भवति अथवा पतिः भवति, कार्यालये उद्योगी भवति, आपणे ग्राहकः भवति. एवं भिन्नभिन्नस्थानेषु तस्य स्वरूपं परिवर्तते. एकः एव बालकः गृहे पुत्रः भवति, एकस्य समीपे गच्छति चेत् पौत्रः भवति, विद्यालयं गच्छति चेत् छात्रः भवति,
क्रीडाङ्गणं गच्छति चेत् क्रीडाकारः भवति, स्थानानि परिवर्तन्ते। एवं क्रियापरिवर्तनेन तस्य स्थानं, भूमिका, रोल् परिवर्तते, अतः विभक्तिः अपि परिवर्तते। कस्मिन् कारके सति का विभक्तिः इति पाणिनिना सूत्रैः निर्दिष्टमस्ति। वयं तत्र पठितवन्तः एव गीतासोपाने प्रथमभागे द्वितीयभागे च, किन्तु तत्र कर्ता कर्म कारणम् इति बहु व्यापकरूपेण वयं निर्दिष्टरूपेण न पठितवन्तः। इदानीम् अत्र लिस्ट् औट् कृत्वा वयं किञ्चित् पठामः। कारकज्ञानाभावे वाक्यप्रयोगे दोषाः भवेयुः। एतत् किमर्थं पठनीयम् इत्युक्ते यदि एतस्य ज्ञानं न भवति अस्माकं तर्हि यत्र प्रथमा करणीया तत्र अन्यां विभक्तिं कुर्मः, तादृशदोषाः भवितुम् अर्हन्ति वाक्येषु। तद्दोषपरिहाराय अस्माभिः कारकविषये पठनीयमस्ति। यथा बालकः चषकं पश्यति इति शुद्धं वाक्यं, किन्तु बालकः चषकं पिबति इति अशुद्धं वाक्यम्। अतः पानक्रियायां चषकः कर्म नास्ति, करणमस्ति। तस्य तृतीया विभक्तिः भवेत्, न तु द्वितीया विभक्तिः। अतः बालकः चषकेन पिबति इति वाक्यं प्रयोक्तव्यं। तर्हि किं नाम कारकम् इत्यस्य अहम् एकां परिभाषाम् उक्तवान्, तत् साक्षात् अर्थं भवन्तः जानन्ति। कारकम् इत्युक्ते करोति, क्रियां निर्वर्तयति, निर्वहति इति एकः अर्थः। క్రియాన్వయి కారకం అంటే సాక్షాత్తు క్రియతో సంబంధం కలిగి ఉండేటువంటిది కారకము. యథా కహ కృతవాన్, కిం కృతవాన్, కేన కృతవాన్, కస్మై కృతవాన్ అనే క్రియ మీద ప్రశ్న వేసినప్పుడు వచ్చేటువంటి ఉత్తరాలన్నీ కారకాలు. వేరే శబ్దము ద్వారా అక్కడ సంబంధం ఉన్నట్లయితే అవి ఉపపద విభక్తులు అని మనం ముందరే చదువుకున్నాం. దాన్ని క్రియ అన్వయీ కారకం, క్రియలో అన్వయాన్ని సాక్షాత్ సంబంధాన్ని పొందేది కారకం ఇది ద్వితీయः अपि अर्थः अस्ति. यत् क्रियया अन्वेति सम्बन्धं प्राप्नोति तत् कारकम् इति. यथा उदाहरणानि पश्यन्तु. पचति, पाचकः पचति. अत्र पाचकः पाकक्रियायाम् अन्वेति, अतः पाचकः इति कर्तृकारकमस्ति. पाचकः इति कारकं. तत् किं कारकम् इत्युक्ते कर्तृकारकम्. अन्नं खादति, सः अन्नं खादति. तत्र अन्नं भक्षणक्रियायाम् अन्वेति एव. कः खादति, सः खादति, कर्तृकारकं. सः किं खादति, अन्नं खादति. अन्नम् अपि कारकमस्ति, कर्मकारकं. परशुना छिनत्ति, कः छिनत्ति, सः छिनत्ति. केन साधनेन, परशुना, गोड्डलि. परशु इत्युक्ते परशुरामः, तस्य आयुधं गोड्डलि. परशुना छिनत्ति. अत्र ఛేదనక్రియాయాం సాక్షాత్ అన్వయः अस्ति. విరగొట్టడం దేనితో అంటే గొడ్డలితో ఇది సంబంధः अस्ति. గొడ్డలి సాధనం. अतः परशुः कारकं, तस्य नाम किं, करणकारकं. पुत्राय धनं ददाति, अत्र पुत्रः दानक्रियायाम् अन्वेति, अतः पुत्रः अपि कारकं. तत्र सम्प्रदानकारकं. यवनि कोरकु, दानक्रियायाः లక్ష్యం अस्ति సంప్రదానం. ఎవరికి ఇచ్చావు, ఇచ్చావు ఎవరికి, అతనికి. అంటే తీసుకునేవాడు ఉంటేనే దానం జరుగుతుంది, తీసుకునేవాడు లేకపోతే దానం అనేటువంటిది జరగదు. అంటే దానంలో ఏ విధంగా అయితే ఇచ్చేవాడు ప్రధానమో దాన క్రియలో తీసుకునేవాడు కూడా ప్రధానమే. సోపానాత్ పతతి, పతన క్రియాయాం పూర్వం ఆధారः నామ యస్మాత్ పతనం భవతి తత్ర పంచమీ భవతి. దేని నుంచి అయితే విడిపోతున్నామో, విడిపోవడం జరుగుతుందో అది అపాదానం అనే కారకం. యథా వృక్షాత్ పతతి, చషకాత్ జలం స్వీకరోతి, జలం తీసుకుంటున్నాడు దేని నుంచి, చషకాత్. తత్ర అపాదాన కారకం. ఆసందే ఉపవిశతి, సహ రమేశः రామः కోపి ఉపవిశతి. కుత్ర అథవా కస్మిన్ ఉపవిశతి, ఆసందే. ఉపవేశనక్రియాయాం ఆసందः ఆధారः अस्ति. కూర్చున్నాడు ఎక్కడ, ఆసంద లేకపోతే కూర్చోలేడు కదా, లేదు నేల మీద కూర్చున్నాడన్న చెప్పాలి. దానికి భూమి తు అస్తి ఆధారः, ఆధారం వినా ఉపవేశనక్రియా न भवति. अतः अत्र आसन्दः उपवेशनक्रियायाम् अन्वेति, तत् कारकम् अधिकरणकारकं. कर्तृकारकं क्रियया साक्षात् अन्वेति. अन्यानि कारकाणि तु परम्परया क्रियायाम् अन्वयं प्राप्नुवन्ति इति ज्ञेयं. कः, रामः.
रामः किं करोति, रामः किं खादति, रामः केन खादति, रामः कस्मै खादति इति क्रमेण कर्ता कर्म क्रिया, कर्ता संप्रदानं क्रिया, कर्ता अपादानं क्रिया, कर्ता करणं क्रिया, कर्ता अधिकरणं क्रिया, एवं सम्बन्धः साक्षात् क्रियापदेन सह। यथा किञ्चित् इतोपि विवरणं वदामि। उपपदविभक्तेः कारकविभक्तेः च पश्यन्तु। अयोध्यायाः राजा गां हस्तेन विप्राय गोष्ठात् गङ्गातीरे ददाति इति वाक्यम्। इदानीं ददाति, कः ददाति? दानस्य कर्ता कः? दशरथः राजा राजा कां ददाति? गां ददाति केन ददाति? हस्तेन ददाति कस्मै ददाति? विप्राय कस्मात् ददाति? गोष्ठकात् गोष्ठात् गङ्गातीरे सर्वत्र ददाति इति क्रियापदमस्ति। ददाति इति क्रियापदं विना तानि उत्तराणि वयं प्राप्तुं न शक्नुमः। किन्तु एकवारं समापयामः, अनन्तरं पृच्छन्तु। राजा कः? कस्याः राजा? अयोध्यायाः राजा इति वाक्ये ददाति इति क्रियापदम् आवश्यकं नास्ति। अयोध्या इति उत्तरस्य। राजा कस्याः अस्ति? अयोध्यायाः अस्ति इति वाक्यं भवति। अतः अयोध्या इति पदं क्रियापदं विनापि भवति इति तात्पर्यम्। इदानीं पृच्छतु अन्नपूर्णा भगिनी, प्रश्नः कः भवतः? महोदय, गोष्ठात् नाम किं महोदय? गोष्ठ अन्टे गोशाला। गोशाला, आं महोदय, धन्यवादः। कृपया तत्पदं त्यक्त्वा मुख्यः विषयः अस्ति कारकविषये, तत्र अवधानं कुर्वन्तु, अनन्तरं पृच्छन्तु। अहं वदामि खलु, समयः अनन्तरं भवति, मध्ये प्रविशन्ति चेत् एषा समस्या भवति। अस्तु, सम्यक् भवतु। गोष्ठम् इत्युक्ते गोशाला। एतेषु राजा ददाति, गां ददाति, हस्तेन ददाति, विप्राय ददाति, गोष्ठात् ददाति, गङ्गातीरे ददाति इत्येतानि वाक्यानि उत्तराणि। अतः दानक्रियायां षडपि कारकाणि अन्वितानि भवन्ति इति स्पष्टम्। कस्य राजा? अत्र क्रियापदम् एव नास्ति इति प्रश्नस्य उत्तरम् अयोध्यायाः राजा इति उत्तरं भवति। तत्र अयोध्यायाः अन्वयः सम्बन्धः राज्ञी अस्ति, न तु दानक्रियायाम्। अतः एषा कारकम् एषा षष्ठी कारकं न भवति इति ज्ञातव्यं। कारकानि कति सन्ति इत्युक्ते षट्। कर्तृकारकं, कर्मकारकं, करणकारकं, संपादनकारकम्, अपादानकारकम्, अधिकरणकारकम्। कर्ता कर्म च करणं, संप्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि षट्। वयं सर्वेषां कारकाणां ज्ञानं क्रमशः प्राप्नुमः। सौकर्यदृष्ट्या अत्र करणकारकात् आरम्भः कृतः अस्ति। नाम प्रयोगदृष्ट्या, अवगमनदृष्ट्या सरलं भवतु इति करणम् आरब्धमस्ति। कर्तृकारकस्य, कर्मकारस्य च विवरणम् अन्ते करिष्यते। एतानि वाक्यानि परिशीलयेत। हरिलालः छुरिकया फलं कर्तयति। सुषमा द्विचक्रिकया विद्यालयं गच्छति। गिरीशः उष्णजलेन स्नानं करोति इति त्रीणि वाक्यानि। अत्र कर्तयति, गच्छति, करोति इति वाक्यानां कर्ता अस्ति हरिलालः, सुषमा, गिरीशः। कर्म भवति फलं, विद्यालयं, स्नानम्। एतेषु प्रथमवाक्ये हरिलालस्य फलकर्तनक्रियायां छुरिका अत्यन्तम् उपकारकं साधनम्, इन्स्ट्रुमेण्ट्, उपकरणमु, साधनमु अनंटां। सुषमायाः विद्यालयगमने द्विचक्रिका साधनमस्ति। गिरीशस्य स्नानक्रियायाम् उष्णजलम् अत्यन्तम् उपकारकं साधनमस्ति। यदि सः शीतजलेन करोति चेत् शीतजलम्, उष्णजलमत्र कारकमस्ति। अतः छुरिका, द्विचक्रिका, उष्णजलम् एतानि त्रीणि करणानि सन्ति। करणम् इत्युक्ते साधनम्, इन्स्ट्रुमेण्ट् इति वयं वदामः। कुत्र? क्रियायां। सैनिकः भुशुण्डिकां धरति। सैनिकस्य आयुधमस्ति, उपकरणमस्ति भुशुण्डिः।
किन्तु सः यदि कर्तयति तत्र साधनं किं भवति? छुरिका एव, न तु भुशुण्डिः। कारणं कर्तयति इति क्रिया छुरिकया एव साधिता भवति, न तु भुशुण्डिकया। संहारे भुशुण्डिका अपि भवितुमर्हति, छुरिका अपि भवितुमर्हति। नाम वाक्ये క్రియా కాస్తి తత్ సాధనార్థం, దాన్ని సాధించడానికి అవసరమైనటువంటి ముఖ్యమైన ఉపకరణం ఏమిటి? ఏది లేకపోతే మనము ఆ పని చేయలేము, దాన్ని సాధనం అంటాం. జానిత యత్ క్రియాసిద్ధౌ, క్రియాసిద్ధౌ ఇత్యుక్తే క్రియాయాः సమాప్తౌ అథవా ఫలస్య ప్రాప్తౌ, ఆ క్రియ ద్వారా ఏదైతే ప్రతిఫలాన్ని ఆశిస్తున్నామో, కర్త ఏదంటే రెండు ముక్కలు చేయడము అనేటువంటిది ఫలం. స్నానం కరోతి అంటే శరీర శుద్ధి. ద్విచక్రిక విద్యాలయ గమనం అంటే విద్యాలయం చేరుకోవడం అనేటువంటి క్రియలో ఏవైతే సాధనాలు ఉన్నాయో వాటికి కరణం ఇది పరం. తదేవ పాణినీయం సూత్రం కిమస్తి? సాధకతమం కరణం ఇది పాణినీయం సూత్రం. పార్శ్వలిఖితమస్తి, పశ్యంతో. సాధకతమం కరణం. క్రియాసిద్ధౌ ప్రకృష్టోపకారకం కారకం కరణసంజ్ఞం స్యాత్ ఇది కౌముద్యాం యద్వయం పఠామः, కౌముదీ इति గ్రంథం, తత్ర లిఖితం భవతి. యత్ సూత్రస్య అర్థः అస్తి. మొదటి వాక్యంలో సరళంగా క్రియాసిద్ధౌ అత్యంతం ఉపకారకం భవతి తత్ కరణకారకం అనేది సామాన్య లౌకికం. శాస్త్రంలో ఉన్న వాక్యము క్రియాసిద్ధౌ ప్రకృష్టోపకారకం కారకం కరణసంజ్ఞం స్యాత్ ఇది పదం. అగ్రిమం కరణకారకాత్ తృతీయా విభక్తి కర్తృకరణయోః తృతీయా ఇది సూత్రేణ భవతి. నామ ప్రథమం కారకసంజ్ఞా భవతి. పాణినీయసూత్రానాం అవగచ్చందు. ఆ కరణం సాధనం అనేటువంటిది ఏది అవుతుంది అనేటువంటిది కారక సూత్రం. సాధకతమం కరణం. ఆ కరణానికి ఏ విభక్తి వస్తుంది అనేటువంటిది తర్వాత ఉంది. ఎందుకనంటే ఒకే కారకానికి వేర్వేరు సందర్భాలలో 2, 2, 3, 3 విభక్తులు వస్తాయి. ఉదాహరణ కోసము కర్తృకారకానికి ఏ విభక్తులు వస్తాయి? ప్రథమ విభక్తి, తృతీయ విభక్తి వస్తుంది. అత తృతీయ విభక్తి కర్తుః अपि भवति, కరణస్య సాధనస్యాపి భవతి. అత एव శ్లోకం సూత్రం పశ్యంతు. కర్తృకరణయోః తృతీయా పాణినీయం సూత్రం. ఏకేనైవ సూత్రేణ సహ తృతీయ విభక్తి ముక్తవాన్. కస్య తృతీయా? కర్తుః अपि తృతీయా, కరణే अपि తృతీయా, ద్వయోః अपि తృతీయా భవతి ఇది పాణినీయం సూత్రం. అతः పూర్వతనవాక్యేషు ఛురికయా ద్విచక్రికయా ఉష్ణజలేన ఇది తృతీయా విభక్తిः ప్రయుక్తా अस्ति. एतानि वाक्यानि पठत यथोदाहरणम् अभ्यासं. बालिका चषकेन पिबति, मन्त्री विमानेन गच्छति, पिता लेखन्या लिखति. एतानि वाक्यानि अत्र एतद् भवन्तः अभ्यासं कुर्वन्तु. क्रिया का अस्ति? पानक्रिया, खननक्रिया, चलनक्रिया, धावनक्रिया, कूर्दनक्रिया इति क्रिया. तत्र करणकारकं किमस्ति? खनित्रं, पादौ, एवं अन्यानि कारकाणि. विमानं, शुण्डा, शुण्डा आकारन्तः शब्दः, नौका, लेखनी, एतानि सन्ति करणकारकाणि. अत्र करणकारकस्य का विभक्तिः? सर्वत्र तृतीया एव अस्ति, पृथक् लेखनीयं नास्ति, तथापि पश्यामः. अत्र कोऽपि प्रश्नः अस्ति वा? पश्यन्तु, एकवारं वदन्तु महोदय. पाठे एकस्मिन् स्थले सन्देहः अस्ति, प्रष्टुं शक्नोमि? अन्ते पृच्छतु महोदय. इदानीं करणकारक अन्ते अन्ते इतोपि निमेषद्वये अहं समापयामि, तदानीं पृच्छतु. करणकारकविषये कस्यापि प्रश्नः अस्ति? महोदय भुषुण्डिका इत्युक्ते का महोदय? पिस्टल्, गन्. अस्तु, धन्यवादः. अन्यः कोऽपि प्रश्नः? सम्प्रदानकारकं पठामः. सम्प्रदानम् इति कारकस्य नाम. यथा कर्ता, कर्म, करणं, तथैव सम्प्रदानमपि कारकम्. उदाहरणानि पश्यन्तु. माता पुत्र्यै मिष्टान्नं ददाति.
సుప్రియా భ్రాత్రే వస్త్రం యచ్చతి శాంతలా దేవాయ నైవేద్యం నివేదయతి. त्रीणि वाक्यानि. एतेषु प्रथमवाक्ये माता स्वसमीपे विद्यमानस्य मिष्टान्नस्य सम्बन्धः पुत्र्या भवतु. अहम् एतत् सर्वं मिष्टान्नं तस्याः निमित्तं ददामि, मम मास्तु इति. एतस्य मिष्टान्नस्य सम्बन्धः पुत्र्यै भवतु, पुत्र्याः कृते अहं वितरणं करोमि, मम समीपे मास्तु इति भावनया दत्तवती. नाम सा खादतु इति भावनया दत्तवती. అంటే తన దగ్గర ఉన్నటువంటి మధురాన్ని పుత్రికి ఇచ్చేయాలి అనుకున్నది ఇచ్చేసింది. ద్వితీయ వాక్యే సుప్రియ వస్త్రస్య సంబంధः భ్రాత్రా భవతు. నా దగ్గర ఉన్న వస్త్రాలన్నీ తమ్ముడికి ఇచ్చేసిస్తాను. సో తమ్ముడు కట్టుకుంటాడు. అంటే నాకు వద్దు ఈ వస్త్రాలు, తమ్ముడికి ఇవ్వాలి, తమ్ముడి కొరకు ఇస్తున్నాను. తర్హి ఇతః పరం తత్ర స్వామిత్వం కస్య భవతి ఇత్యుక్తే భ్రాతుః భవతి. తృతీయ వాక్యే నైవేద్యం దేవాయ దదాతి. యత్ भावनया वयं दद्मः, यद्यपि वयमेव खादामः, किन्तु भावः कः? एतदहं देवाय समर्पयामि, देवस्य अस्ति एतत्. देवः खादितवान्, अवशिष्टं देवस्य प्रसादरूपेण अहं खादामि. नाम समर्पणभावेन अहं समर्प्य अवशिष्टम् अहं त्यक्तम् अहं खादामि इति भावः. तर्हि सर्वत्रापि किमस्ति? यद्ददाति यच्छति निवेदयति इति त्रिषु अपि कर्ता माता सुप्रिया शान्तला कर्मपदम् अन्यम् उद्दिश्य यच्छन्ति, अन्यस्मै भवतु इति चिन्तयन्ति. तृतीये वाक्ये शान्तला नैवेद्यस्य सम्बन्धः देवेन भवतु इति इच्छति. अतः तादृशवातावरणं यत्र भवति, नाम अहं यत् कार्यं करोमि तद् अस्मै ददामि, अस्मै यच्छामि, अस्मै समर्पयामि, अस्मै निवेदयामि इति कर्म कर्ता स्वयं कर्मपदं यम् उद्दिश्य करोति, समर्पयति. तत्र चतुर्थी विभक्तिः, तेषां नाम अस्ति सम्प्रदानं. पुत्री भ्राता देवः सम्प्रदानम् इति उच्यते. अत्र जानन्तु, कर्ता कर्मणः सम्बन्ध, कर्ता स्वयं पनि चेसेवाडु कर्मणः सम्बन्धः येन सह भवतु इति चिन्तयति, तस्य नाम भवति सम्प्रदानं. कर्मणा सूत्रं, पाणिनीयसूत्रं, कर्मणा यम् अभिप्रयति, మిష్టాన్నము ఇవ్వాలనుకుంటున్నాను, తినిపించాలనుకుంటున్నాను. ఎవరి చేత అంటే మిష్టాన్నాన్ని పుత్రికి, కూతురుకు. భ్రాత్రే వస్త్రం దేవాయ నైవేద్యం ఇది కర్మ ద్వారా కర్మపదం అస్య భవతు ఇది అహం చింతయన్నస్మి. తాదృశస్య సంప్రదానం ఇది నామ. కర్మణ యం అభిప్రయతి, ఎవరిని ఉద్దేశించి చేస్తామో తస్య కిం నామ సంప్రదానం. కర్త కర్మణ యం సంబంధం ఇచ్చతి సహ సంప్రదాన సంజ్ఞః స్యాత్ ఇది సూత్రార్థः. సంప్రదాన, అక్కడ యాని పడింది, తప్పు ఉంది. సంప్రదాన కారకా చతుర్థీ విభక్తి. సూత్రం కిం? చతుర్థీ సంప్రదానే. అతః పూర్వతనేషు వాక్యేషు పుత్ర్యై భ్రాత్రే దేవాయ ఇది సర్వత్ర చతుర్థీ విభక్తి అస్తి ఇది తాత్పర్యం. एतानि वाक्यानि परिशीलयन्तु. बालिका शिशवे पुष्पं ददाति. अत्र बालिका कर्ता, दानं क्रिया, धनं कर्म, पुष्पं कर्म. पुष्पं यम् उद्दिश्य ददाति, शिशु उद्दिश्य ददाति. अतः शिशवे इति चतुर्थी. अग्रे स्वामी देवकाय धनं यच्छति, अग्रजा देवाय पुष्पम् अर्पयति, माता पुत्राय उपहारं ददाति, पिता देवाय नैवेद्यं निवेदयति, सैनिकः देशाय प्राणान् समर्पयति, प्रकाशः देवदत्ताय पत्रं वितरति इति वाक्यानि. अत्र क्रिया, कर्ता, कर्म, सम्प्रदानम् एतानि पदानि लेखनीयानि सन्ति. अत्र कस्यापि सन्देहः अस्ति? प्रष्टुं शक्नुवन्ति? యచ్చతి అన్న చోట కూడా దానక్రియ అనే రాసుకోవాలి. యచ్చతి అన్న చోట ఏం క్రియ? యచ్చన క్రియ అని ఉండదు, దానక్రియ అనే పదం. నివేదయతి ఇత్యుక్తే నివేదన క్రియ, సమర్పయతి సమర్పణ క్రియ ఇది లేఖనీయం. किन्तु यच्छति इत्यत्र किं लेखनीयं? दानक्रिया इति लेखनीयं. इदानीं पृच्छन्तु. चतुर्थी विभक्ति सम्प्रदानकारके प्रश्नः अस्ति कस्यापि? महोदय, बालिका शिशवे पुष्पं ददाति, एकवारं विवरणं।
बालिका शिशवे पुष्पं ददाति इति वाक्ये क्रियापदमस्ति आं ददाति। महोदय। कः ददाति? बालिका ददाति। बालिका किं ददाति इत्युक्ते पुष्पं। पुष्पं कम् उद्दिश्य ददाति? शिशुम् उद्दिश्य। पुष्पदानस्य अभिप्रायः कुत्र अस्ति इत्युक्ते शिशौ अस्ति। అతః ఎవరిని ఉద్దేశించి ఆ దానం చేయడం జరుగుతుంది అంటే ఈ పుష్పం ఎవరి దగ్గరికి వెళ్ళాలనుకుంటున్నాను? శిశువునకు సంబంధం. సో శిశవే ఇది చతుర్థీ విభక్తి. అత్ర తర్హి దదాతి ఇది దానక్రియ, కర్త బాలిక, కర్మ పుష్పం, కారకమస్తి సంప్రదానకారకమస్తి శిశుః. అతః శిశవే ఇది చతుర్థీ విభక్తి. స్పష్టం? आं महोदय, धन्यवादः महोदय। अस्तु, अन्यः कोऽपि प्रश्नः अस्ति कस्यापि? भवतु। इतः तृतीय अपादानकारकम्, अधिकरणकारकं, कर्तृकारकं, कर्मकारकम् इतोपि चत्वारः विषयाः सन्ति। ततः परं वयम् इतोपि विषयान् पठिष्यामः। इदानीं महोदय प्रसादराव महोदय भवतः प्रश्नः कः? महोदय पाठे गृहीयाः इति पदमस्ति, मद्गृहीयाः। गृहीयाः रूपं किं महोदय? भवदीयाः, भवत्, भवतः सम्बद्धाः इति तद्भिन्नं। तदीयाः, भवदीयाः, मदीयाः इत्युक्ते सम्बन्धार्थे इय इति प्रत्ययः। रूपं समानं दृश्यते किन्तु सर्वनामशब्दाः। तत्र पश्यन्तु, भवदीयाः, त्वदीयाः, मदीयाः इति अत्र अस्ति। तत्र भवः, तस्मिन् स्थाने ये भवन्ति ते। उदाहरणार्थं भारते ये भवन्ति ते सर्वेपि भारतीयाः। नगरे ये भवन्ति नगरीयाः। तथा गृहे ये भवन्ति, मम गृहे ये भवन्ति ते सर्वेपि गृहीयाः इत्यर्थः। तत्र ये भवन्ति इत्यर्थे ईया इति प्रत्ययः भवति, तद्धितप्रत्ययः। भवदीयाः अध्यापकाः पदं प्रयुक्तमस्ति। तत्र किञ्चित् क्लेशः अनुभूयते। भवदीया अध्यापकाः सामान्यतः मदीयाः, त्वदीयाः, भवदीयाः स्वामित्वं सूचयति। अत्र तु सम्बन्धः एव। भवतः अध्यापकः विश्वविद्यालयस्य अध्यापकाः उचितं दृश्यते। भवदीयाः अध्यापकाः कथं साधु इति। भवत्सम्बन्धिनः नाम अध्यापकाः बहवः सन्ति। तत्र भवन्तं ये पाठितवन्तः भवत्सम्बन्धिनः ये इत्यर्थे भवदीयाः इति शब्दः भवति। यथा छात्राः अपि लिखन्ति त्वदीयः, युवर्स् स्टूडेण्ट् इति लिखामः। छात्राः बहवः सन्ति किन्तु मम समीपे ये पाठन्ति ते मदीयाः छात्राः। अतः अहं किं लिखोमि? मदीयाः छात्राः। अहं यदा लिखामि भवदीयः आचार्यः अथवा भवदीयः शिष्यः, एकवचनं वदन्नस्मि अहम्। अत्र गुरवः बहवः सन्ति इति भवदीयाः आचार्याः इति बहवः ये अध्यापितवन्तः इत्यर्थे। सामान्यसम्बन्धे षष्ठी। षष्ठी अर्थे रिलेशन् अर्थे ईया इति प्रत्ययः, तद्धितप्रत्ययः। भवतः अध्यापकाः भवदीयाः अध्यापकाः द्वयोरपि समानार्थकौ एव। किन्तु भवतः इत्यत्र षष्ठी, अत्र भवदीया इति ईय प्रत्ययेनैव कथितमस्ति। अतः षष्ठी न भवति, प्रथमाविभक्तिः भवति। तद् अध्यापकशब्दस्य विशेषणं भविष्यति। आं महोदय, एवं सः भेदः। धन्यवादः। वयं सर्वेपि भारतीयाः, वयं सर्वेपि भारते जन्म प्राप्तवन्तः इति तत्र भवः ఉండేటువంటి ఆధారాన్ని బట్టి చెప్పేటువంటి స్థానము గృహీయాః భవదీయాః అనేటువంటిది వేరు. భవదీయాః అనేటువంటిది సంబంధార్థంలో వచ్చినటువంటి షష్ఠి అర్థంలో వచ్చింది. భారతీయాః అనేటువంటిది సప్తమి అర్థంలో వచ్చినటువంటి ఈ అప్రత్యయం. విభక్తి కొంచెం వేరుగా ఉంటుంది. అస్తు స్పష్టం? ధన్యవాదాలు. अस्तु, तर्हि अद्य वयमत्र कक्षां समापयामः। पुनः वयं श्वः पठामः। श्वः अपि कक्षा अस्ति अस्माकं।
श्वः अपि पठामः। इदानीं शान्तिमन्त्रेण कक्षां वयम् अत्र समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। नमो नमः। शुभरात्रिः सर्वेभ्यः। श्वः पुनः मिलामः।